श्रीवेङ्कटेश्वर प्रपत्तिः। ईशानां जगतोऽस्य वेङ्कटपतेर्विष्णोः परां प्रेयसीं तत्त्वच्छः स्थलनित्यवासरसिकां तच्छान्तिसंवर्धिनीं पद्मालङ्कृतपाणिपल्लवयुगां पद्मासनस्थां श्रियं वात्सल्यादिगुणोज्ज्वलां भगवतीं वन्दे जगन्मातरं। श्रीमन्कृपाजलनिधे कृतसर्वलोक सर्वज्ञशक्तनववत्सल सर्वशेषिन् स्वामिन् सुशीलसुलभाश्रितपारिजात श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। आनूपुरार्पित सुजात सुगन्धिपुष्प सौरभ्यसौरभकरौ समसन्निवेशौ सौम्यौ सदानुभवनेऽपि नवानुभाव्यौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। सद्यो विकासि समुदित्वर सान्द्रराग सौरभ्य निर्भर सरोरुह साम्यवार्तां सम्यक् साहसपदेषु विलेखयन्तौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। रेखामयध्वज सुधाकलशातपत्र वज्राङ्कुशाम्बुरुह कल्पक शङ्कुचक्रैः भव्यैरलङ्कृततलौ परतत्त्वचिह्नैः श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। ताम्नोदरद्युतिपराजितपद्मरागौ ब्राह्मैर्महोभिरभिभूतमहेन्द्रनीलौ उद्यन्नङ्काशुभिरुदस्तशशाङ्कभासौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। सप्रेमभीतिकमलाकरपल्लवाभ्यां संवाहनेऽपि सपदि क्लममादधानौ कान्ताभवाग्मन सगोचर सौकुमार्यौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। लक्ष्मीमही तदनुरूपनिजानुभाव नीलादिदिव्यमहिषीकरपल्लवानाम् आरुण्यसङ्क्रमणतः किल सान्द्ररागौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। नित्याननमद्विधि शिवादिकिरीटकोटि प्रत्युक्तदीप्तनवरत्नमहाप्ररोहैः नीराजनाविधमुदारमुपाददानौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। विष्णोः पदे परम इत्युदितप्रशंसौ यौ मध्व उत्स इति भोग्यततायुप्युतापात्तौ भूयस्ततेति तव पाणितलप्रदिष्टौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। पार्थाय तत्सदृशसारथिना त्वयैव यौ दर्शितौ स्वचरणौ शरणं व्रजेति भूयोऽपि मह्यं ह्यतौ करदर्शितौ ते श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। मूर्मग्निकालयफने विकटाटवीषु श्रीवेङ्कटाद्रिशिखरे शिरसि श्रुतीनां चित्तेऽप्यनन्यमनसां सममाहितौ ते श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। अम्लानहर्षधवनीतलकीर्णपुष्पौ श्रीवेङ्कटाद्रिशिखराभरणायमानौ आनन्दिताखिलमनो नयनौ नवतवैतौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। प्रायप्रपन्नजनता प्रथमावगाह्नौ मातुस्तनाविव शिशोरमृतायमानौ प्राप्तौ परस्परतुलामतुलान्तरौ ते श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। सत्वोत्तरैः सततसेव्य पदाम्बुजेन संसारतारकदयादृगच्छलेन संव्योपयन्तृमुना मम दर्शितौ ते श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। श्रीषष्ट्र्या घटिकया त्वदुपायभावे प्राप्ये त्वयि स्वयमुपेयतया स्फुरन्त्या नित्याश्रिताय निरवध्यगुणाय तुभ्यं स्यां किङ्करो वृषगिरीश न जातु मह्यम् इति श्रीवेङ्कटेशप्रपत्तिः।